घोरे मां नियोजयसि केशव। व्यामिश्रेणेव वाक्येन बुद्धिं मोहयसीव मे। तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ। ज्ञानयोगेन सांख्यानां कर्मयोगेन योगिनां। न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते। न चरन्यासनादेव सिद्धिं समधिगच्छति। न हि कश्चित् क्षणमपि जातु तिष्ठति अकर्मकृत्। कार्यते ह्यः कर्म सर्वप्रकृतिजैर्गुणैः। कर्मेन्द्रियाणि संयम्य यास्ते मनसा स्मरन्। इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्त्विन्द्रियाणि मनसा नियम्यारभते कर्मेन्द्रियैः कर्मयोगं तपसा स विशिष्यते। वीर्यं कुरु कर्मत्वं कर्मज्यायो ह्यकर्मणः। शरीरयात्रा विचते न प्रसिद्धेय कर्मणः। यज्ञार्थात् कर्मणो यत्र लोकोऽयं कर्मबन्धनः। तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। सह यज्ञा प्रजा सृष्ट्वा पुरोवाच प्रजापतिः। अनेन रसविष्यत्वं एष गोष्ठिष्ठकामधो। देवान् भावयतानेन ते देवा भावयन्तु वः। परस्परं भावयन्तः श्रेयः परम् अवाप्स्यताम्। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभाविताः। तैर्दत्तान् अप्रदायेभ्यो यो भुङ्क्तेस्तेन एव सः। यज्ञानिष्ठासिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः। भुञ्जते ते त्वकं पापा ये पचन्त्यात्मकारणात्। अन्नात् भवन्ति भूतानि पर्जन्यादन्नसम्भवः। यज्ञात् भवति पर्जन्यो यज्ञकर्मसमुद्भवः। कर्म ब्रह्मोद्भवं विद्धि ब्रह्माक्षरसमुद्भवम्। तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम्। एवं प्रवर्तितं चक्रं नानुवर्तयति यः। अगायुरिन्द्रियारामो मोहं पार्थ स जीवति। यस्त्वात्मा रतिरेव स्यात् आत्मतृप्तश्च मानवः। आत्मनेव च सन्तुष्टः कस्य कार्यं न विद्यते। नैव तस्य कृतेनार्थो न कृतेनेह कश्चन। न तस्य सर्वभूतेषु कश्चित् कर्तव्यमाश्रयः। तस्मादसक्तः सततं कार्यं कर्म समाचर। असक्तो ह्याचरन् कर्म परमाप्नोति पूरुषः। कर्मणैव हि संसिद्धिम् आश्रिता जनकादयः। लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि। यद्यदाचरति श्रेष्ठः तद्तदेव करो जनः। स यद्प्रमाणं कुरुते लोकस्तदनुवर्तते। तमे पार्थास्ति कर्तव्यं त्रिषु लोकेषु किञ्चन। नानवाप्तम् अवाप्तव्यं वर्त एव च कर्मणि। यदि ह्याव्यं न वर्तेयं जातु कर्मणि अगन्त्रियः। मामर्त्यान् वर्तन्ते मनुष्याः पार्थ सर्वशः। उत्सिरेयुरिमे लोकाः न तुभ्यं कर्मचेदहम्। सङ्करस्य च कथास्याम् उपहन्यं महावचः। सक्ता कर्मण्यविद्वांसो यथा कुर्वन्ति भारत। कुर्याद् विद्वान् सदा सक्तः लोकसङ्ग्रहम्। न बुद्धिभेदं जनयेत् अज्ञानं कर्मसङ्गिनां। जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन्। प्रकृते क्रियमाणानि गुणैः कर्माणि च सर्वशः। अहङ्कारविमूढात्मा कर्ताहम् इति मन्यते। तत्त्वविद्दु
सर्वज्ञानविमूढस्थानचेतसः सदृशं चेष्टते स्वस्याः प्राकृते ज्ञानवानपि प्रकृतिन्यासि भूतानि निग्रहामि न करिष्यति इन्द्रियस्येन्द्रियस्यार्थे रागद्वेषौ व्यवस्थितौ तयोर्नावसमागच्छेत् तौ ह्यस्य परिपन्थिनौ श्रेयान् स्वधर्मो विगुणः परधर्मः स्वनुष्ठितः स्वधर्मे निधनं श्रेयः परधर्मो भयावहः अर्जुन उवाच अततेन प्रयुक्तोऽयं पापं चरति पूरुषः अनिच्छन्नपि वाष्णेय बलादिबलयोजितः श्रीभगवानुवाच कामयेष क्रोधयेष रजोगुणसमुद्भवः महासनो महापाप्मा विद्येनैनवैरिणम् भूमिरेवं निर्यदादशो मलेन च यतोऽर्थेन वृतो गर्भास्तथा तेनेव मावृतम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुःखूरेण नरेण च इन्द्रियाणि मनोबुद्धिर्मस्याधिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानम् आवृत्य देहिनम् तस्मात् त्वम् इन्द्रियाण्यादौ नियम्य भरतर्षभ पाप्मानं प्रजान्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्याहुरिन्द्रियेभ्यः परं मनः मनसासु परा बुद्धिर्यो बुद्धेः परसस्तु सः एवं बुद्धे तदनुभूत्वा संस्थाप्यात्मानमात्मना जनिशत्रुं महाबाहो कामरूपेन्दुराशदम् तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। ॐ तत्सत् सर्वं श्रीकृष्णार्पणमस्तु। ॐ तत्सत् सर्वं श्रीकृष्णार्पणमस्तु। ॐ तत्सत् सर्वं श्रीकृष्णार्पणमस्तु। हरे कृष्णा कृष्ण कृष्ण हरे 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 राम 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 हरे हरे। हरे कृष्ण